जन्मादस्य यतोऽन्वयादितरतश्चार्थेष्वभिज्ञः स्वराट् तेने ब्रह्महृदयादिकवये मुह्यन्ति यत्सूरयः तेजो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि धर्मः प्रोजितकैटवोऽत्र परमो निर्मत्सराणां सतां वेद्यं वास्तवमत्र वस्तु शिवदं तापत्रयोन्मूलनम् श्रीमद्भागवते महामुनिकृते किं वा परैरीश्वरः सद्यो हृद्यवरुध्यतेऽत्र कृतभिः शुश्रूषुभिस्तत्क्षणात् निगमकल्पतरोर्गलितं फलं सुखमुखाद् अमृतद्रवसंयुतं पिबत भागवतं रसमालयं मुहुरहो रसिका भुवि भावुकाः नैमिषे निमिषक्षेत्रे ऋषयः शौनकादयः सत्रं स्वर्गाय लोकाय सहस्रसममासत त एकदा तु मुनयः प्रातुर्हुतहुताग्नयः सत्कृतं सूतमासीनं पपत्सुरिदमादरात् ऋषयः ऊचुः त्वया खलु पुराणानि सेतिहासानि चानघ आख्यातान्यप्युधीतानि धर्मशास्त्राणि यान्युत यानि वेदविदां श्रेष्ठो भगवान् बादरायणः अन्ये च मुनयः सूता परावरविदो विदुः वेथत्वं सौम्य तत्सर्वं तत्त्वतस्तदनुग्रहात् ब्रूयुः स्निग्धस्य शिष्यस्य गुरवो गुह्यमप्युत तत्र तत्राञ्जसायुष्मन् भवता यद् विनिश्चितं पुंसामीकान्ततः श्रेयस्तन्नः संसितुमर्हसि प्रायेणाल्पायुषः सभ्य कलावस्मिन् युगे जनाः मन्दासु मन्दमतयो मन्दभाग्या हि पद्रुताः पूर्णी भूरि कर्माणि श्रोतव्यानि विभागशः अतः साधोऽत्र यत्सारं समुद्धृत्य मनीषया ब्रूहि न श्रद्धानानां येनात्मा सम्प्रसीदति सूतजानासि भद्रं ते भगवान् सात्वतां पतिः देवक्यां वसुदेवस्य जातो यस्य चिकीर्षया तन्नः शुश्रूष्यमाणानाम् अर्हस्यङ्गानुवर्णितुं यस्यावतारो भूतानां क्षेमाय च भवाय च आपन्नः संसृतिं घोरां यन्नाम विवशो गृणन् ततः सद्यो विमुच्येत यद् बिभेति स्वयं भयं यत्पादसंश्रयः सूत मुनयः प्रशमायनाः सद्यः पुनन्त्य उपस्पृष्टः स्वर्धुन्यापोऽनुसेवया को वा भगवतस्तस्य पुण्यश्लोकैड्यकर्मणः शुद्धिकामो न शृणुयाद् यशः कलिमलापहं तस्य कर्माण्युदाराणि परिगीतानि सूरिभिः ब्रूहि नः श्रद्धानानां लीलया ददतः कला अथाख्या हि हरेर्धीमन् अवतार कथा शुभा लीला विदधतः स्वैरम् ईश्वरस्यात्ममायया वयं तु न वितृप्यामा उत्तमश्लोकविक्रमे यशृण्वतां रसज्ञानां स्वादु स्वादु पदे पदे कृतवान् किल कर्म वीर्याणि सह रामेण केशवः अतिमर्त्यानि भगवान् गूढः कपटमानुषः कलिमागतमाज्ञाया क्षेत्रेऽस्मिन् वैष्णवे वयम् आसीन दीर्घसत्रेण कथायां सक्षणा हरे त्वं न सन्दर्शितो धात्रा दुस्तरं निस्थितिर्षितां कलिं सत्त्वहरं पुंसां कर्णधारा इवार्णवं ब्रूहि योगेश्वरे कृष्णे ब्रह्मण्ये धर्मवर्मणि स्वां काष्ठामधुनोपेते धर्मः कं शरणं गतः इति श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथमस्कन्धे नैमिष्योपाख्याने प्रथमोऽध्यायः। ओम नमो भगवते वासुदेवाय। द्वितीयोऽध्यायः। व्यास उवाच इति सम्प्रश्नसंहृष्टो विप्राणां रोमहर्षणिः प्रतिपूज्य वचस्तेषां प्रवक्तुमुपचक्रमे। सूत उवाच यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातर आजुहावा पुत्रेति तन्मयतया तरवो भिनेन्दुस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। यः स्वानुभावमखिलश्रुतिसारमेकम् अध्यात्मदीपमतिदर्शतां तमोन्धं संसारिणां करुणयः पुराणगुह्यं तं व्याससूनमुपयामि गुरुं मुनीनां।
नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। मुनयः साधु पृष्टोऽहं भवद्भिर्लोकमङ्गलं यत्कृतः कृष्णसम्प्रश्नो येनात्मासु प्रसीदति। स वै पुंसां परो धर्मो यतो भक्तिरधोक्षजे अहैत्वकीय प्रतिहता ययात्मा सम्प्रसीदति। वासुदेवे भगवती भक्तियोगः प्रयोजितः जनयत्याशु वैराग्यं ज्ञानं च यदहेतुकं। धर्मः स्वनुष्ठितः पुंसा इक्ष्वाक्सेन कथासु यः नोत्पादयेद् यदि रतिं श्रम एव हि केवलम्। धर्मस्य हि आपवर्गस्य नार्थोऽर्थायोपकल्पते नार्थस्य धर्मकान्तस्य कामो लाभाय हि स्मृतः। कामस्येन्द्रिय प्रीतिर्लाभो जीवेत यावता जीवस्य तत्त्वजिज्ञासा नार्थो यश्चेह कर्मभिः। वदन्ति तत्तत्त्वविदस्तत्त्वं यज्ज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवानिति शब्दते। तत्श्रद्धाना मुनयो ज्ञानवैराग्ययुक्तया पश्यन्त्यात्मनि चात्मानं भक्त्या श्रुतगृहीतया। अतः पुंभिर्द्विजश्रेष्ठा वर्णाश्रमविभागशः स्वनिष्ठितस्य धर्मस्य संसिद्धिर्हरितोषणं। तस्मादेकेन मनसा भगवान् सात्वतां पतिः श्रोतव्यः कीर्तितव्यश्च ध्येयः पूज्यश्च नित्यदा। यदनुध्यासिना युक्तः कर्मग्रन्थि निबन्धनं चिन्तन्ति कोविदास्तस्य को न कुर्यात् कथारतिं। शुश्रूषोः श्रद्धधानस्य वासुदेवकथारुचिः स्यान्महत्सेवया विप्रः पुण्यतीर्थनिषेवणात्। शृण्वतां सकथां कृष्णः पुण्यश्रवणकीर्तनः हृदयन्तस्तु हि भद्राणि विधुनोति श्रुत्सतां। नष्टप्रायेषु भद्रेषु नित्यं भागवतसेवया भगवती उत्तमा श्लोके भक्तिर्भवति नैष्टिकी। तदा रजस्तमो भावः कामलोभादयश्च ये चेत एतैरनाविद्धं स्थितं सत्त्वे प्रसीदति। एवं प्रसन्नमनसो भगवद्भक्तियोगतः भगवत्तत्त्वविज्ञानं मुक्तसङ्गस्य जायते। विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि दृष्ट एवात्मनीश्वरे। अतो वै कवयो नित्यं भक्तिं परमया मुदा वासुदेवे भगवती कुर्वन्त्यात्मप्रसादनीं। सत्वं रजस्तम इति प्रकृतेर्गुणांस्तैः युक्तः परं पुरुष एक इहास्य दत्ते। सत्यादये हरिविरिञ्च हरेति संज्ञाः श्रेयांसि तत्र खलु सत्त्वतनोर्नृणां स्युः। पार्थिवा दारुणो धूमस्तस्मादग्निस्त्रयीमयः तमसस्तु रजस्तस्मात् सत्त्वं यद् ब्रह्मदर्शनं। वेजिरे मुनयोथाग्रे भगवन्तम् अधोक्षजं सत्त्वं विशुद्धं क्षेमाय कल्पन्ते येन तानिह। मुमुक्षुवो घोररूपान् हित्वा भूतपतिनथ नारायणकलः शान्ता भजन्ति हि अनसूयवः। रजस्तमः प्रकृतया समशीला भजन्ति वै पितृभूतप्रजेशादीन् श्रियश्वर्यप्रजेप्सवः। वासुदेवपरा वेदा वासुदेवपरा मखा वासुदेवपरा योगा वासुदेवपरा क्रिया। वासुदेवपरं ज्ञानं वासुदेवपरं तपः वासुदेवपरो धर्मो वासुदेवपरा गतिः। स एवेदं सदर्जाग्रे भगवान् आत्ममायया सदसदरूपया चासौ गुणमय्या गुणे विभुः। तया विलसितेष्वेषु गुणेषु गुणवानिव अन्तः प्रविष्ट आभाति विज्ञानेन विजृम्भितः। यथा हि वहितो वह्निर्दारुष्वेकः स्वयोनिषु नानैव भाति विश्वात्मा भूतेषु च तथा पुमान्। असौ गुणमयैर्भावैर्भूतसूक्ष्मेन्द्रियात्मभिः स्वनिर्मितेषु निर्विष्टो भुङ्क्ते भूतेषु तद्गुणान्। भावयत्येष सत्त्वेन लोकान् वै लोकभावनः लीलावतारनिरतो देवतिर्यङ्नरादिषु। इति श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथमस्कन्धे नैमिषोपाख्याने द्वितीयोऽध्यायः। ओम नमो भगवते वासुदेवाय। तृतीयोऽध्यायः। सूत उवाच जगृहे पौरुषं रूपं भगवान् महदादिभिः सम्भूतं षोडशकलम् आदौ लोकसृक्षया। यस्याम्बसि शयानस्य योगनिद्रां वितन्वतः नाभिहृदाम्बुजादासीद् ब्रह्मा विश्वसृजाम्पतिः। यस्यावयवसंस्थानै कल्पितो लोकविस्तरः तद्वै भगवतो रूपं विशुद्धं सत्त्वमूर्जितम्। पश्यन्तदो रूपमदभ्रचक्षुषा सहस्रपादोरुभुजाननाद्भुतं। सहस्रमूर्ध्ना श्रवणाक्षिनासिकं सहस्रमौल्यम्बरकुण्डलोलसत्। एतन्नानावताराणां निदानं बीजमव्ययं यस्यांशाय न सर्जन्ते देवतिर्यङ्नरादयः।
स एव प्रथमं देवः कौमारं सर्गमाश्रितः चचार दुश्चरं ब्रह्मा ब्रह्मचर्यमखण्डितं द्वितीयं तु भवायस्य रसातलगतां महीम् उद्धरिष्यनुपादत्त यज्ञेशः सौकरं विपु तृतीयं ऋषिसर्गं च देवर्षित्वमुपेत्य सः तन्त्रं सात्वमाचष्ट नैष्कर्म्यं कर्मणां यतः तुर्ये धर्मकला सर्गे नरनारायणावृषि भूत्वात्मोपशमोपेतम् अकरोद दुश्चरं तपः पंचमः कपिलो नाम सिद्धिशः कालविप्लुतं प्रोवाच सुरये सांख्यं तत्त्वज्ञानविनिर्णयम् षष्ठमत्रेरपत्यत्वं वृतः प्राप्तो न सूयया आन्वीक्षकीलमलर्काय प्रह्लादादिभ्य ऊचिवान् ततः सप्तम आकुत्यां रुचिर्यज्ञोऽभिजायत स यामाद्यः सुरगणैरपात् स्वायम्भुवान्तरम् अष्टमे मेरुदेव्यां तु नाभिर्जाता उरुक्रमः दर्शयन् वर्त्मधीराणां सर्वाश्रम नमस्कृतं ऋषिभिर्याचितो भेजे नवमं पार्थमं विभो वपुः दुग्धे मामौषधिर्विप्रास्तेनायं स उषत्तमः रूपं स जगृहे मास्यं चाक्षुषो दधि संप्लवे नाव्यारोप्य महिमय्याम् आपाद वैवस्वतं मनुः सुरासुराणां ददधिं मथनतां मन्दराचलं दध्रेकमठरूपेण पृष्ठ एकादशे विभु तान्वन्तरं द्वादशमं त्रयोदशममेव च आपयत् सुरानन्यान् मोहिन्या मोहयन् स्त्रिया चतुर्दशं नारसिंहं बिभ्रद्दैत्येन्द्रमूर्जितं दधार करजैर्वक्षस् एरकां कटकृत यथा पंचदशं वामनकं कृत्वा गादध्वरं बले पदत्रयं याचमानः प्रत्यादिस्सु त्रिविष्टिपम् अवतारे षोडशमे पश्यन् ब्रह्मद्रुहो नृपान् त्रिसप्तकृतवः कुपितो निक्षत्रान् करोन्महिं ततः सप्तदशे जातः सत्यवत्यां पराशरात् चक्रे वेदतरुः शाखा दृष्ट्वा पुंसोऽल्पमेधसः नरदेवत्वमापन्नः सुरकार्य चिकीर्षया समुद्रनिग्रहादीनि चक्रे वीर्याणितः परम् एकोनविंशे विंशतिमे वृष्णिषु प्राप्य जन्मनि रामकृष्णाविति भुवो भगवान् हरद्भरम् ततः कलौ सम्प्रवृत्ते सम्मोहाय सुरद्विषां बुद्धो नाम्नञ्जनसुतः कीकटेषु भविष्यति अथासौ युगसन्ध्यायां दस्युप्रायेषु राजसु जनिता विष्णुयशसो नाम्ना कल्किर्जगत्पतिः अवतारा हि संख्येया हरे सत्त्वनिधेर्द्विजा यदा यथा विदासिनः कुल्यः सरसः स्युः सहस्रशः ऋषयो मनवो देवा मनुपुत्रो महोजसः कलः सर्वे हरेरेव स प्रजापतयस्तथा एते चांशः कलः पुंसः कृष्णस्तु भगवान् स्वयम् इन्द्रारिव्याकुलं लोकं मृडयन्ति युगे युगे जन्म गुह्यं भगवतो य एतत् प्रयतो नरः सायं प्रातः गृह्णन् भक्त्या दुःखग्रामाद्विमुच्यते एतद्रूपं भगवतो हि रूपस्य चिदात्मनः मायागुणैर्विरचितं महदादिभिरात्मनि यथा नभसि मेघौघो रेणुर्वा पार्थिवो निले एवं दृष्टरिदृश्यत्वम् आरोपितम् अबुद्धिभिः अतः परं यदव्यक्तम् अव्यूढगुणव्यूहितम् अदृष्टाश्रितवस्तुत्वात् सजीवो यत्पुनर्भवः यत्रिमे सदसदरूपे प्रतिषिद्धे सुसंविदा अविद्यात्मनि कृते इति तद्ब्रह्मदर्शनं यदेषु परता देवी माया वैशारदी मतिः सम्पन्न एवेति त्वदुर्महिम्नि स्वे महीयते एवं जन्मानि कर्माणि हि कर्तुरजनस्य च वर्णयन्ति स्म कवयो वेदगुह्यानि हृतपते स वा इदं विश्वममोघलीलः सज्जत्यवत्यत्ति न सज्जतेऽस्मिन् भूतेषु चान्तर्हित आत्मतन्त्रः षड्वर्गिकं जिग्रति षड्गुणेशः न चास्य कश्चिन्निपुणेन धातुर् एवैति जन्तुः कुमनीश ऊतिः नामानि रूपाणि मनोवचोभिर्सन्तन्वतो नटचार्यम् इवाज्ञः स वेद धातुः पदवीं परस्य दुरन्तवीर्यस्य रथाङ्गपाणिः यो मायया सन्ततयानुवृत्त्या भजेत तत्पादसरोजगन्धम् अथेह धन्या भगवन्त इत्थं यद्वासुदेवे अखिललोकनाथे कुर्वन्ति सर्वात्मकमात्मभावं न यत्र भूयः परिवर्त उग्रः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् उत्तमश्लोकचरितं चकार भगवान् ऋषि निःश्रेयसाय लोकस्य धन्यं स्वस्तयनं महत्तदिदं ग्राह्यामास सुतम् आत्मवतां वरं सर्ववेदेतिहासानां सारं समुद्रितं स तु संश्रवयामास महाराजं परीक्षितं
प्रायोपविष्टं गंगायां परितं परमर्षिभिः कृष्णे सुधामुपगते धर्मज्ञानादिभिः सह कलौ नष्टदृशामेषा पुराणार्को धुनोदितः तत्र कीर्तयतो विप्रा विप्रर्षे भूरि तेजसः अहं चाद्यगमं तत्र निविष्टस्तदनुग्रहात् सोऽहं वः श्रावयिष्यामि यथाधीतं यथामति इति श्रीमद्भागवते महापुराणे पारमहंस्यायां सहितायां प्रथमस्कन्धे नैमिषारण्योपाख्याने तृतीयोऽध्यायः। ओम नमो भगवते वासुदेवाय। चतुर्थोऽध्यायः। व्यास उवाच इति ब्रुवाणां संस्तूय मुनीनां दीर्घसत्रिणां वृद्धः कुलपतिः सूतं बृहद्व्रचः शौनको ब्रवीत्। शौनक उवाच सूत सूत महाभागा वदनो वदतां वर कथां भागवतीं पुण्यां यदाह भगवान् शुकः कस्मिन् युगे प्रवृत्तेयं स्थाने वा केन हेतुना कुतः संचोदितः कृष्णः कृतवान् संहितां मुनि तस्य पुत्रो महायोगी समदृग् निर्विकल्पकः एकान्तमतिरुन्निद्रो गूढ़ो मूढ इवेयते दृष्ट्वा नुयान्तं ऋषिमात्मचमप्यनग्नं देव्यो ह्रिया परिदधुर्न सुतस्य चित्रम् तद्वीक्ष्य पृच्छति मुनौ जगतुस्तवास्थि स्त्रीपुंविदा न तु सुतस्य विविक्तदृष्टेः कथमालक्षितः पौरे सम्प्राप्तः कुरु जाङ्गलान् उन्मत्तमुखजडवद् विचरन् गजसह वै कथं वा पाण्डवे यस्या राजर्षे मुनिना सह संवादसमभूतात यत्रेषा सात्वती श्रुतिः स गोदोहनमात्रं हि गृहेषु गृहमेधिनाम् अवक्ष्यते महाभागस्तीर्थी कुर्वंस्तदाश्रमम् अभिमन्युसुतं प्रवृत्तः प्राहुर्भागवतोत्तमं तस्य जन्म महाश्चर्यं कर्माणि च गृणीहिनः स सम्राटकस्य वा हेतु पाण्डुनामानवर्धनः प्रायोपविष्टु गंगायाम् अनादृत्यादिराश्रियं नमन्ति यत्पादनिकेतमात्मनः शिवाय हानियधनानि शत्रवः कथं सवीरः श्रियमङ्गदुस्त्यजां युवैशतोस्तृष्टमहो सहासुभिः शिवाय लोकस्य भवाय भूतये य उत्तमश्लोकपरायणा जनाः जीवन्ति नात्मार्थमसौ पराश्रयं मुमोच निर्विद्य कुतः कलेवरं तत्सर्वं नः समाचक्ष्व पृष्टो यदिह किञ्चन मन्ये त्वां विषये वाचं स्नातमन्यत्र छान्दसात् सुत उवाच द्वापरे समनुप्राप्ते तृतीये युगपर्यये जातः पराशराद्योगी वासव्यां कलया हरे स कदाचित् सरस्वत्या उपस्पृश्य जलं शुचिः विविक्तदेशे आसीन उदिते रविमण्डले परावरज्ञ स ऋषिः कालेनाव्यक्तरंहसा युगधर्मव्यतिकरं प्राप्तं भुवि युगे युगे भौतिकानां च भावानां शक्तिह्रासं च तत्कृतम् असद्धानानि सत्त्वान् दुर्मेधान् हर्षितायुषः दुर्भगांश्च जनान् वीक्ष्य मुनिर्दिव्येन चक्षुषा सर्ववर्णाश्रमाणानां यदध्यौ हितममोघदृग् चातुर्होत्रं कर्म शुद्धं प्रजानां वीक्ष्य वैदिकं विदधाद् अज्ञसन्तत्यै वेदमेकं चतुर्विधम् ऋग यजुर्सामथार्वाख्या वेदाश्चत्वार उद्धृताः इतिहासपुराणं च पंचमो वेद उच्यते तत्र वेदधरः पैलः सामगो जैमिनिः कविः वैशम्पायन एवैको निष्णातो यजुषामत अथर्वाङ्गिरसामासीत् सुमन्तुर्दारुणो मुनिः इतिहासपुराणानां पिता मेरो महर्षिणः त एतर्षयो वेदं स्वं स्वं व्यसन एकधा शिष्यः प्रशिष्य तत्शिष्यैर्वेदास्ते शाखिनो भवन् त एव वेदा धारयन्ते पुरुषैर्यथा एवं चकार भगवान् व्यासः कृपणवत्सलः स्त्रीशूद्रद्विजबन्धूनां त्रयी न श्रुतिगोचरा कर्म श्रेयसि मूढानां श्रेय एवं भवेदिह इति भारतमाख्यानं कृपया मुनिना कृतम् एवं प्रवृत्तस्य सदा भूतानां श्रेयसि द्विजाः सर्वात्मकेनापि यदा नातुष्यहृदयं ततः नातिप्रसिद्धहृदयः सरस्वत्यास्तटेषु च वितर्कयन् विविक्तस्थ इदं चोवाच धर्मवित् ऋतव्रतेन हि मया छन्दांसि गुर्वो अग्नयः मानिता निर्व्यलीकेन गृहीतं चानुशासनं भारतव्यपदेशेन हि आम्नायर्थश्च दर्शितः दृश्यते यत्र धर्मादि स्त्रीशूद्रादिभिरप्युत तथापि बत मे दह्यो आत्मा चैवात्मना विभो असम्पन्नैवा भाति ब्रह्मवर्चस्य सत्तमः किं वा भागवता धर्मा न प्रायेण निरूपिताः प्रियाः परमहंसानां त एव हि अच्युतप्रिया तस्यैवमखिलात्मानं
तस्यैवमखिलमात्मानं मन्यमानस्य खिद्यतः कृष्णस्य नारदोऽभ्यागाद् आश्रमं प्रागुदाहृतम् तम अभिज्ञाय सहसा प्रत्युत्थायागतं मुनिः पूजयामास विधिवन् नारदं सुरपूजितम् इति श्रीमद्भागवते महापुराणे पारमहंस्यायां सहितायां प्रथम स्कन्धे नैमिष्योपाख्याने चतुर्थोऽध्यायः। ओं नमो भगवते वासुदेवाय। पंचमोऽध्यायः। सूत उवाच अथ तं सुखमासीन उपासीनं बृहस्रवा देवर्षि प्राह विप्रश्रीं वीणापाणिस्मयन्निवा। नारद उवाच पाराशर्य महाभागा भवतः कच्चिदात्मना परितुष्यति शारीर आत्ममानस एव वा। जिज्ञासितं सुसम्पन्नम् अपि ते महदद्भुतं कृतवान् भारतं यस्त्वं सर्वार्थपरिबृंहितं। जिज्ञासितम् अधीतं च यत्तद् ब्रह्म सनातनम् अथापि शोचस्यमात्मानम् अकृतार्थ इव प्रभो। व्यास उवाच अस्तेव मे सर्वमिदं त्वयोक्तं तथापि नात्मा परितुष्यते मे। तन्मूलमव्यक्तमगाधबोधं पृच्छामहे त्वात्मभवात्मभूतं। स वै भवान् वेद समस्तगुह्यम् उपासितो यत् पुरुषः पुराणः। परावरेशो मनसैव विश्वं सृजत्यवत्यत्तिगुणैरसङ्गः। तं पर्यटन् अर्क इव त्रिलोकीरन्तश्चरो वायुरिवात्मसाक्षी। परावरे ब्रह्मणि धर्मतो वृतैः स्नातस्य मे न्यूनमलं विचक्ष्व। श्रीनारदोवाच भवतानुदितप्रायं यशो भगवतो मलं येनैवासौ न तुष्येत मन्ये तद्दर्शनमखिलम्। यथा धर्मादयश्चार्था मुनिवर्यानुकीर्तितः न तथा वासुदेवस्य महिमा हि अनुवर्णितः। न यद्वचश्चित्रपदं हरेर्यशो जगत्पवित्रं प्रगृणीत कर्हिचित्। तद्वायसं तीर्थमुशन्ति मानसा न यत्र हंसा निर्मन्तु शिक्षया। तद्वाग्विसर्गो जनतागविप्लवो यस्मिन् प्रतिश्लोकमबद्धवत्यपि नामान्यनन्तस्य यशो अंकितानि यत्। शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यप्यच्युत भाववर्जितं। न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः शश्वतभद्रमीश्वरे न चार्पितं कर्म यदप्यकारणम्। अथो महाभाग भवानमोघदृक्शुचिश्रवः सत्यरतोऽधृतव्रतः। उरुक्रमस्याखिल बन्धमुक्तये समाधिनानुस्मर तद्विचेष्टितम्। ततोऽन्यथा किंचन यद विविक्षतः पृथक् दृशस्तत्कृतरूपनामभिः। न कुत्रचित् क्वापि चतुस्थितः मतिर्लभेत वाताहत नौरिवास्पदं। जुगुप्सितं धर्मकृतेन शासतः स्वभावरक्तस्य महान् व्यतिक्रमः। यद्वाक्यतो धर्म इतीतरः स्थितो न मन्यते तस्य निवारणं जना। एक मिनट। विचक्षणोऽस्यार्हति वेदितुं विभोरनन्तपारस्य निवृत्तितः सुखं। प्रवर्तमानस्य गुणैरनात्मनस्ततो भवान् दर्शय चेष्टितं विभो। त्यक्त्वा सुधर्मं चरणाम्बुजं हरेर्भजन्न पक्पोऽथ पते ततो यदि। यत्र क्वा भद्रमभूतमुष्य किं को वार्थ आप्तो भजतां सुधर्मतः। तस्यैव हेतो प्रयतेत कोविदो न लभ्यते यद भ्रमतामुपर्यधः। तल्लभ्यते दुःखवदन्यतः सुखं कालेन सर्वत्र गभीरनुहसा। न वै जनो जातु कथञ्चनाव्रजेन् मुकुन्द सेवन्य अवदङ्ग संसृतिं। स्मरन् मुकुन्दाङ्घ्रि उपगूहनं पुनर्विहातुमिच्छेन रसग्रहो जतः। इदं हि विश्वं भगवान् वितरो यतो जगत्स्थान निरोध संभवा। तद्धि स्वयं वेद भवांस्तथापि वे प्रादेशमात्रं भवतः प्रदर्शितम्। त्वमात्मानमात्मानमवेह्य मोघदृक् परस्य पुंसः परमात्मनः कलाम्। अजं प्रजातं जगतः शिवाय तन्महानुभावोऽभ्युदयोऽधिगण्यताम्। इदं हि पुंसस्तपसः श्रुतस्य वा स्विष्टस्य सूक्तस्य च बुद्धिदत्तयोः। अविच्युतो अर्थ कविभिर्निरूपितो यदुत्तम श्लोक गुणानुवर्णनम्। अहं पुरातीत भवे भवं मुने दास्यस्तु कस्याश्चन वेदवादिनां। निरूपितो बालक एव योगिनां शुश्रूषुणे प्रावृषि निर्विविक्षताम्। ते मय्यपेताखिल चापलिर्भके दान्ते धृत क्रीडनकेऽनुवर्तिनि। चक्रुः कृपां यद्यपि तुल्यदर्शनाः शुश्रूष्यमाणे मुनयो अल्पभाषिणी।
उच्चिष्टलेपाननुमोदितो द्विजैः सकृतस्म भुञ्जे तदपास्तकिलभिषय एवं प्रवृत्तस्य विशुद्धचेतसस्तद्धर्म एवात्मरुचिः प्रजायते तत्रान्वहं कृष्णकथा प्रगायताम् अनुग्रहेणा शृण्वं मनोहरा ताः श्रद्धया मेऽनुपदं विशृण्वतः प्रियश्रवसि अङ्गममा भवद्रुचिः तस्मिन् तदा लब्धरुचिर्महामुने प्रियश्रवस्य स्खलिता मतिर्मम ययाहमेतद् सदसत्स्वमायया पश्ये मयि ब्रह्मणि कल्पितं परे इत्थं शरप्रावृषिकावृतु हरेर्विशृण्वतो मेऽनुसवं यशोमलं संकीर्त्यमानं मुनिभिर्महात्मभिर्भक्तिः प्रवृत्तात्मरजस्तमोपः तस्यैवं मेऽनुरक्तस्य प्रश्रुतस्य हतेन सह सद्धानस्य बालस्य दान्तस्यानुचरस्य च ज्ञानं गुह्यतमं यत् तत् साक्षात् भगवतोदितम् अन्ववोचन् गमिष्यन्तः कृपया दीनवत्सलः येनैवाहं भगवतो वासुदेवस्य वेदसः मायानुभावमविदं ये न गच्छन्ति तत्पदम् एतत् संसूचितं ब्रह्मंस्तापत्रय चिकित्सितं यदीश्वरे भगवती कर्म ब्रह्मणि भावितम् आमयो यस्य भूतानां जायते येन सुव्रतः तदेव हि आमयं द्रव्यं न पुनाति चिकित्सितम् एवं नृणां क्रिया योगा सर्वे संसृति हेतवा त एवात्मविनाशाय कल्पन्ते कल्पिताः परे यदत्र क्रियते कर्म भगवत परितोषणं ज्ञानं यत्तदधीनं हि भक्ति योग समन्वितं कुर्वाणा यत्र कर्माणि भगवत् शिक्षया सकृत् गृह्णन्ति गुणनामानि कृष्णस्यानुस्मरन्ति च नमो भगवते तुभ्यं वासुदेवाय धीमहि प्रद्युम्नाय अनिरुद्धाय नमः संकर्षणाय च इति मूर्तभिधानेन मन्त्रमूर्तिम् अमूर्तिकं यजेत यज्ञपुरुषं ससमयगदर्शनः पुमान् इमं स्वनिगमं ब्रह्मन् अवेत्य मदनुष्ठितम् अदान्मे ज्ञानमैश्वर्यं स्वस्मिन् भावं च केशव त्वमप्यदभ्रश्रुतविश्रुतं विभो समाप्यते येन वेदां विभुप्सितुम् आख्याहि दुःखैर्मुहुरर्दितात्मनां संक्लेश निर्वाणमुशन्ति नान्यथा। वो पाठ भेद बता रहे, आख्या ही प्रख्या ही वैसे बोल रहे हैं। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां प्रथम स्कंदे व्यास नारद संवादे पंचमोऽध्याय। ओम नमो भगवते वासुदेवाय। षष्ठोऽध्यायः। सूत उवाच एवं निशम्य भगवान् देवर्षिर्जन्म कर्म च भूय पपृच्छतं ब्रह्मन् व्यासा सत्यवती सुतः। व्यास उवाच भिक्षुभिर्विप्रवसिते विज्ञानदृष्टिभिस्तव वर्तमानो वयस्याद्य ततः किमकरोत् भवान् स्वयंभुव कयावृत्या वर्तितं ते परं वयः कथं चेदमुदस्राक्षिः काले प्राप्ते कलेवरम् प्राकल्पविषयामेतां स्मृतिं ते सुरसत्तमा न हि एषा व्यवधात् काला एष सर्वनिराकृतिः। नारदोवाच भिक्षुभिर्विप्रवसिते विज्ञानदेष्टुभिर्मम वर्तमानो वयस्याद्य तत एतदकारशम् एकात्मजामि जननी योषन्माणा मूढा च किङ्करी मय्यात्मजे अनन्यगतौ चक्रे स्नेहानुबन्धनं सा स्वतन्त्रा न कल्पात् सीद् योगक्षेमं ममेच्छति ईशस्य हि वशे लोको योषादारुमय्यथा अहं च तद् ब्रह्मकुले उषीवांस्तदपेक्षया दिग्देशकालव्युत्पन्नो बालकः पञ्चहायनः एकदा निर्गतां गेहा दुहन्तीं निशिगां पथि सर्पदशोत्पदा स्पृष्टः कृपणां कालचोदितः तदा तदहम् ईशस्य भक्तानां शमभीप्सितः अनुग्रहं मन्यमानः प्रातिष्ठं दिशमुत्तरां स्फीताञ्जनपदांस्तत्र पुरुग्राम व्रजाकरान् खेटखर्वटवाटिश्च वनानीपवनानि च चित्रधातुविचित्रादिनिभभग्नभुजद्रुमान् जलाशयान् शिवजलान् नलिनीः सुरसेविताः चित्रसुनः पत्ररथैर्विभ्रमद् अमरश्रियः नलवेणुशरस्तम्भकुशकीचकगह्वरम् एका एवाति यातोऽहं द्राक्षं विपिनं महत् घोरं प्रतिभयाकारं व्यालोलूकशिवाजिरिं परिश्रान्तेन्द्रियात्माहं त्रुटपरीतो बुभुक्षितः स्नात्वा पीत्वा हृदे नद्या उपस्पृष्टो गतश्रमः तस्मिन्निर्मनुजेरण्ये पिपलपोस्थ आस्थितः आत्मनात्मानमात्मस्थं यथा श्रुतम् अचिन्तयम् ध्यायतश्चरणाम्बोजं भावनिर्जितचेतसा औत्कण्ठ्याश्रुकलाक्षस्य हृदासीन्मे शनैर्हरि प्रेमातिभरनिर्भिन्नो पुलकाङ्गोऽतिनिवृतः आनन्दसम्प्लवे लीनो नापश्यन् उभयं मुने
रूपं भगवतो यत्तत् मनः कान्तं शुचापहम् अपश्यन् सहसोतस्थे वैक्लव्यादुर्मना इव दिदृक्षुस्तदहं भूयः प्रणिधाया मनो हृदि वीक्षमाणोऽपि नापश्यन् अवितृप्त इवातुरः एवं वितन्तं विजने मामाह गोचरो गिरां गम्भीरश्लक्ष्णया वाचा शुचः पश्यमन् इव हन्तास्मि जन्मनि भवान् न मां द्रष्टुमिहार्हति अविपक्वकषायाणां दुदर्शोऽहं कुयोगिनां सकृद्दर्शितं रूपम् एतत् कामायते नघ मत्कामः शनकैः साधुर्सर्वान् मुच्यते हृच्छयान् सत्सेवया दीर्घया ते जाता मयि दृढामतिः हित्वा वद्यमिमं लोकं गन्ता मज्जनतामसि मतिर्मयि निबध्येयं न विपद्येत कर्हिचित् प्रजासर्गनिरोधेऽपि स्मृतिश्च मदनुग्रहात् एतावदुक्तो परराम तन्महद् भूतं नभो लिङ्गमलिङ्गमीश्वरम् अहं च तस्मै महतां महीयसे श्रीष्णावनामं विदधेनुकम्पितः नामान्यनन्तस्य हतत्रपः पठन् गुह्यानि भद्राणि कृतानि च स्मरन् गां पर्यटनस्तुष्टमनागतस्पृहा कालं प्रतीक्षन् विमदो विमत्सरः एवं कृष्णमतिर्ब्रह्मन् असक्तस्य मिलात्मनः कालः प्रादुरभूत्काले तडितसौदामनि यथा प्रयुज्यमाने मयितां शुद्धां भागवतीं तनुम् आरब्धकर्म निर्वाणो निपतत् पाञ्चभौतिकः कल्पान्त इदमादाय शयानियं वस्य दन्वतः शिष्यैश्वरनुप्राणं विवशेरन्तरम् अन्तरहं विभो सहस्रयुगपर्यन्त उत्थायेदं सुशिक्षितः मरीचिमिश्रा ऋषयः प्राणेभ्यो हम च जग्गिरे अंतर्बहिश्च लोकान् स्त्रीन् पर्येम्यस्कन्दितव्रतः अनुग्रहान् महाविष्णुरविघाता गतिः क्वचित् देवदत्तामिमां वीणां स्वरब्रह्म विभूषितां मूर्छयित्वा हरिकथां गायमानश्चराम्यहं प्रगायतः स वीर्याणि तीर्थपादः प्रियश्रवाः आहूत इव मे शीघ्रं दर्शनं याति चेतसि एतद्धियातुरचित्तानां मात्रास्पर्शेच्छया मुहुः भवसिन्धुप्लवो दृष्टो हरिचर्यानुवर्णनं यमादिभिर्योगपथै कामलोभो हतो मुहुः मुकुन्दसेवया यद्वत् तथात्माध्यानशाम्यति सर्वं तदिदमाख्यातं यत्पृष्टोऽहं त्वया नघ जन्मकर्मरहस्यं मे भवतश्चात्मतोषणं सूत उवाच एवं सम्भाष्य भगवान् नारदो वासवीसुतम् आमन्त्रीवीणां रणयन् ययौ यादृच्छिको मुनि अहो देवर्षिधन्योऽयं यत्कीर्तं शारङ्गधन्वनः गायन्माद्यन् इदं तन्त्र्या रम्यत्यातुरं जगत् इति श्रीमद्भागवते महापुराणे पारमहंस्यायां संहितायां प्रथमस्कन्धे व्यासनारायण संवादे षष्ठोऽध्यायः। ओम तत्सत्। हरे कृष्णा कृष्ण कृष्ण